त्रिपुरसुन्दरी अष्टकं by श्री आदिशङ्कराचार्य। कदम्बवनचारिणीं मुनिकदम्बकादम्बिनीं नितम्बचितभूधरां सुरनितम्बिनी सेवितां नवाम्बुरुहलोचनाम् अभिनवाम्बुदश्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीम् आश्रये। कदम्बवनवासिनीं कनकवल्लकीदारिणीं महार्हमणिभारिणीं मुखसमुल्लसत्वारुणीं दयाविभवकारिणीं विशदरोचनाचारिणीं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीम् आश्रये। कदम्बवनशालया कुचभरोल्लसन्मालया कुशोपमितशैलया गुरुकृपालसत्त्वेलया मदारुणकपोलया मधुरगीतवाचालया कयापि घननीलया कवचिता वयं लीलया कदम्बवनमध्यगां कनकमण्डलोपस्थितां षडम्बुरुहवासिनीं सततसिद्धसौदामिनीं विडम्बितजपारुचिं विकचचन्द्रचूडामणिं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये। कुचाञ्चितविपाञ्चिकां कुटिलकुन्तलालङ्कृतां कुशेशयनिवासिनीं कुटिलचित्तविद्वेषिणीं मदारुणविलोचनां मनसि जारिसम्मोहिनीं मतङ्गमुनिकन्यकां मधुरभाषिणीमाश्रये। स्मरेत् प्रथमपुष्पिणीं रुधिरबिन्दुनीलाम्बरां गृहीतमधुपात्रिकां मदविघूर्णनेत्राञ्चलां घनस्तनभरोन्नतां गलितचूलिकां श्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये। सकुङ्कुमविलेपनाम् अलकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बरां जपाकुसुमबासुरां जपविधौ स्मरामम्बिकाम् पुरन्दरपुरन्द्रिका चिकुरबन्धसैरन्द्रिकां पितामहपतिव्रता पटुपटीरचर्चारतां मुकुन्दरमणिमणि लसदलं क्रियाकारिणीं भजामि भुवनाम्बिकां सुरवधूटिका चेटिका।